ॐ नमो भगवते वासुदेवाय। श्रीमद्भागवतमहापुराणं सप्तमः स्कन्धः। अथ प्रथमोऽध्यायः। राजोवाच। समः प्रियः सुहृद्ब्रह्मन् भूतानां भगवान् स्वयम्। इन्द्रस्यार्थे कथं दैत्यानवधीद्विषमो यथा। न ह्यस्यार्थः सुरगणैः साक्षान्निःश्रेयसात्मनः। नैवासुरेभ्यो विद्वेषो नोद्वेगश्चागुणस्य हि। इति नः सुमहाभाग नारायणगुणान् प्रति संशयः सुमहान् जातस्तद्भवांश्छेत्तुमर्हति। श्रीशुक उवाच। साधुपृष्टं महाराज हरेश्चरितमद्भुतं यद्भागवतमाहात्म्यं भगवद्भक्तिवर्धनं। गीयते परमं पुण्यं ऋषिभिर्नारदादिभिः। नत्वा कृष्णाय मुनये कथयिष्ये हरेः कथां। निर्गुणोऽपि ह्यजो व्यक्तो भगवान् प्रकृतेः परः। स्वमाया गुणमाविश्य बाध्यबाधकतां गतः। सत्वं रजस्तम इति प्रकृतिर्नात्मनो गुणाः। न तेषां युगपद्राजन् ह्रास उल्लास एव वा। जयकाले तु सत्त्वस्य देवर्षीन् रजसोऽसुरान्। तमसो यक्षरक्षांसि तत्कालानुगुणो भजत्। ज्योतिरादिरिवा भाति सङ्घातान्न विविच्यते। विन्दन्त्यात्मानमात्मस्थं मथित्वा कवयोऽन्ततः। यदा सिसृक्षुः पुर आत्मनः परो रजः सृजत्येष पृथक् स्वमायया। सत्त्वं विचित्रासुरिरंसुरीश्वरः शयिष्यमाणस्तम ईरयत्यसौ। कालं चरन्तं सृजतीश आश्रयं प्रधानपुंभ्यां नरदेव सत्यकृत्। य एष राजन्नपि काल ईशिता सत्त्वं सुरानीकमिवैधयत्यतः। तत्प्रत्यनीकानसुरान् सुरप्रियो रजस्तमस्कान् प्रमिणोत्युरुश्रवाः। अत्रैवोदाहृतः पूर्वम् इतिहासः सुरर्षिणा। प्रीत्या महाक्रतौ राजन् पृच्छते जातशत्रवे। दृष्ट्वा महाद्भुतं राजा राजसूये महाक्रतौ। वासुदेवे भगवति सायुज्यं चेदि भूभुजः। तत्रासीनं सुरऋषिं राजा पाण्डुसुतः क्रतौ। पप्रच्छ विस्मितमना मुनीनां शृण्वतामिदं। युधिष्ठिर उवाच। अहो अत्यद्भुतं ह्येतद्दुर्लभैकान्तिनामपि। वासुदेवे परे तत्त्वे प्राप्तिश्चैद्यस्य विद्विषः। एतद्वेदितुमिच्छामः सर्व एव वयं मुने। भगवन्निन्दया वेनो द्विजैस्तमसि पातितः। दमघोषसुतः पाप आरभ्य कलभाषणात्। सम्प्रत्यमर्षि गोविन्दे दन्तवक्त्रश्च दुर्मतिः। शपतो रसकृद्विष्णुं यद्ब्रह्म परमव्ययं। श्वित्रो न जातो जिह्वायां नान्धं विविशतुस्तमः। कथं तस्मिन् भगवति दुरवग्राहधामनि। पश्यतां सर्वलोकानां लयमीयतुरञ्जसा। एतद्भ्राम्यति मे बुद्धिर्दीपार्चिरिव वायुना। ब्रूह्येतदद्भुततमं भगवांस्तत्र कारणम्। श्रीशुक उवाच। राज्ञस्तद्वच आकर्ण्य नारदो भगवान् ऋषिः। तुष्टः प्राह तमाभाष्य शृण्वत्यास्तत्सदः कथाः। नारद उवाच। निन्दनस्तव सत्कारन्यक्कारार्थं कलेवरं। प्रधानपरयो राजन्न विवेकेन कल्पितं। हिंसा तदभिमानेन दण्डपारुष्ययोर्यथा। वैषम्यमिह भूतानां ममाहमिति पार्थिव। यन्निबद्धोऽभिमानोऽयं तद्वधात् प्राणिनां वधः। तथा न यस्य कैवल्यादभिमानोऽखिलात्मनः। परस्य दमकर्तुर्हि हिंसा केनास्य कल्प्यते। तस्माद्वैरानुबन्धेन निर्वैरेण भयेन वा। स्नेहात् कामेन वा युञ्ज्यात् कथञ्चिन्नेक्षते पृथक्। यथा वैरानुबन्धेन मर्त्यस्तन्मयतामियात्। न तथा भक्तियोगेन इति मे निश्चिता मतिः। कीटः पेशस्कृतारुद्धः कुड्यायां तमनुस्मरन्। संरम्भभययोगेन विन्दते तत्स्वरूपताम्। एवं कृष्णे भगवति मायामनुज ईश्वरे। वैरेण पूतपाप्मानस्तमापुरनुचिन्तया। कामाद्वेषाद्भयात् स्नेहाद्यथा भक्त्येश्वरे मनः। आवेश्य तदघं हित्वा बहवस्तद्गतिं गताः। गोप्यः कामाद् भयात् कंसो द्वेषाच्चैद्यादयो नृपाः। सम्बन्धाद् वृष्णयः स्नेहाद्यूयं भक्त्या वयं विभो। कतमोऽपि न वेन स्यात् पञ्चानां पुरुषं प्रति। तस्मात् केनाप्युपायेन मनः कृष्णे निवेशयेत्। मातृष्वसेयो वश्चैद्यो दन्तवक्त्रश्च पाण्डव। पार्षदप्रवरौ विष्णोर्विप्रशापात् पदाच्युतौ। युधिष्ठिर उवाच, कीदृशः कस्य वा शापो हरिदासाभिमर्शनः। अश्रद्धेय इवाभाति हरेरेकान्तिनां भवः। देहेन्द्रियासु हीनानां वैकुण्ठपुरवासिनां देहसम्बन्धसम्बद्धमेतदाख्यातुमर्हसि। नारद उवाच, एकदा ब्रह्मणः पुत्रा विष्णोर्लोकं यदृच्छया सनन्दनादयो जग्मुश्चरन्तो भुवनत्रयं। पञ्चषड्ढायनार्भाभाः पूर्वेषामपि पूर्वजाः दिग्वाससः शिशून् मत्वा द्वास्थौ तान् प्रत्यषेधताम्। अशपन् कुपिता एवं युवां वासं न चार्हथः। रजस्तमोभ्यां रहिते पादमूले मधुद्विषः। पापिष्ठाम् आसुरीं योनिं बालिशौ यातमाश्वतः। एवं शप्तौ स्वभवनात् पतन्तौ तैः कृपालुभिः। प्रोक्तौ पुनर्जन्मभिर्वां त्रिभिर्लोकाय कल्पताम्। जग्नाते तौ दितेः पुत्रौ दैत्यदानववन्दितौ। हिरण्यकशिपुर्ज्येष्ठो हिरण्याक्षोऽनुजस्ततः। हतो हिरण्यकशिपुर्हरिणा सिंहरूपिणा। हिरण्याक्षो धरोद्धारे बिभ्रतासौ करं वपुः। हिरण्यकशिपुः पुत्रं प्रह्लादं केशवप्रियं जिघांसुरकरोन्नाना यातना मृत्युहेतवे। सर्वभूतात्मभूतं तं प्रशान्तं समदर्शनं भगवत्तेजसा स्पृष्टं नाशक्नोद्धन्तुमुद्यमैः। ततस्तौ राक्षसौ जातौ केशिन्यां विश्रवसुतौ। रावणः कुम्भकर्णश्च सर्वलोकोपतापनौ। तत्रापि राघवो भूत्वा न्यहनच्छापमुक्तये। रामवीर्यं श्रोष्यसि त्वं मार्कण्डेयमुखात् प्रभो। तावेव क्षत्रियौ जातौ मातृष्वस्रात्मजौ तव। अधुना शापनिर्मुक्तौ कृष्णचक्रहतांहसौ। वैरानुबन्धतीव्रेण ध्यानेनाच्युतसात्मतां नीतौ पुनर्हरेः पार्श्वं जग्मतुर्विष्णुपार्षदौ। युधिष्ठिर उवाच, विद्वेषोदयिते पुत्रे कथमासीन्महात्मनि। ब्रूहि मे भगवन् येन प्रह्लादस्याच्युतात्मता। इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां सप्तमस्कन्धे प्रह्लादचरितोपक्रमे प्रथमोऽध्यायः।